याः शोधनम् एव न शक्यते। अत एव वासनायाः सती एव तस्य आराधनादिभिः और चक्रार्पणं पूजनं भक्त्याः गुरुक्रमम् अनुसृत्य तस्याः वासनायाः शोधनं भवति। तस्य नाम भवति मनमथमन्त्रविधिः। मनमथः नाम मनांसि मथयति इति मनमथ। मनांसि जनानां मनांसि मथयति, अत एव अस्य नाम मनमथः। मनमथः, तो ये मनमथः एकस्तु मनमथः वर्तते, द्वितीयः मनमथस्य भगवान् श्रीकृष्णः अपि साक्षात् मनमथः इति रासपञ्चाध्याय्याम् आगच्छति। मनमथस्य अपि मनः मथनात् मनमथः। तो तत्र उभयोः एव कामकलायाः महाकामकलायाः अविनाभावः अत्र अभिप्रेत। मथनस्य पुरामपि मोहकरं व्यथिताखिल सिद्धसुरादिगणम् अजकला प्रथमा वनिशान्तिभिर्युतसुधाकर खंड विकाशिभिः। अजकला अकारस्य प्रथमा कला अकारः, तस्य अग्रे ककारः, ककार अर्धककारः, अवलिः लकारः, शान्तिः ईकारः और सुधाखंड विकाशिः तत्र अनुस्वारः नादः। एभ्यः यन्मन्त्रं निष्पद्यते, बीजाक्षरं निष्पद्यते, तस्य नाम भवति मनोभुवः। निगदितो मनुरेश मनोभुवः सकल धर्म सुखार्थ यशो वः। धर्मस्य प्रापकः मनुः लिखति। रामचंद्र महाभागा धर्मस्य मोक्षा इत्यस्मिन् इच्छाशक्तिः वर्तते, बुभुक्षायामपि इच्छाशक्तिः वर्तते। और यद् किमपि पृथिव्यां मुमुक्षा बुभुक्षा अतिजिगमिषा जिज्ञासा तत्सर्वम् इच्छाशक्त्या प्रेरिता वर्तते। अतएव ज्ञानस्य सप्तभूमिकासु सर्वादौ शुभ इच्छा भवति। तत्र इच्छायाः अभावः अत्र नाभिप्रेतम्। सति इच्छायाः सतीव तस्य शोधनं परिष्कारः कृते सति उत्तरोत्तरेषु अर्थात् मुमुक्षा इत्यादिषु स्वरूपावस्थानादौ इच्छा जायते। यदि इच्छा एव न स्यात् तर्हि क्वापि कस्यापि प्रवृत्तिः न संभवति। अतएव निगदितो मनुरेश मनोभुवः। मनोभुवः मनसि यः कामः तस्य एष मनोः निगदितः सकल धर्म सुखार्थ यशो वः। अनेन धर्मः धर्माविरुद्ध भूतेषु कामोऽस्मि भरतर्षभ इत्युक्तं भगवता। धर्म सुखार्थ, सुख अर्थात ऐहिकम आमुष्मिकम अपि विषेन्द्रिय सन्निकर्षजन्यं सुखम अर्थ यशो वः। तेन कीर्तिरपि भवति। अविहितेन धर्मस्य अविहितस्य कामस्य सेवनेन अपकीर्तिर्भवति, विहितस्य सेवनेन कीर्तिर्भवति। यशो वः ऋष्यादिकाश सम्मोहन गायत्री मनोभुवः प्रोक्ता। सम्मोहन ऋषिः, मनोभुवः गायत्री। बीजेन क्लां क्लीं क्लूं क्लैं क्लौं क्लः इत्यनेन अंगन्यासादिकम्। अस्य ध्यानं किं स्यात्? वासो माल्यदामांगरागम स्वकरकलितपाशं साङ्कुशास्त्रेषु चापम् मणिमय मुकुटाद्यैः दीप्तमाकल्पजातैः अरुणनलिनसंस्थं चिन्तयेद् अंगयोनिम्। अंगयोनिः मकरम्, अंगयोनिं कामम्, अरुणम् अरुणवासः रक्तवर्णं रक्तवासा माल्य अंगरागादिभिः विभूषितम्। स्वहस्ताभ्यां पाशम् अंकुशम् और चापम् मणिमय मुकुटादिभिः तैदीप्यमानः अरुणनलिन संस्थम् अरुणकमलस्य उपरि संस्थितं चिन्तयेदङ्गयोनिम्। तरणिलक्षमनुमादरात्। अस्य एकाक्षरमन्त्रः 12 लक्षपर्यन्तम् आदरपूर्वकं जपनीयम्। तत्र भगवतः श्रीकृष्णस्य एव अक्षरात्मकत्वात् अस्य 12 लक्ष तद्बुद्ध्या क्रियते। यतोहि कामस्य मनमथस्य सर्वत्र प्रतीपत्वात् भगवतः कामस्य प्रतीपानां विघ्नानाम् अपहारगत्वात्, तो ये कामपरः
मन्त्रः भगवतः कृष्णस्यैव वर्तते। तरणिनक्षमं मनुमादरात् समभिजप्य हुनेच्च दशांशतः। आदरपूर्वकं 12,00,000 जप्त्वा दशांशः अर्थात् सहस्राधिक विंशति 12,000 यावत् तस्य होमं कुर्यात्। तदनु किंशुकजैः किंशुकैः प्रसवैः शुभैः त्रिमधुरार्द्रतरैः निजसिद्धये होमं कुर्यात्। अस्य मोहनं द्रावणं त्रासनं स्तम्भनम् आकर्षणं द्राविणी ह्लादिनी क्लिन्ना क्लीदिनी कामस्य शक्तयः सन्ति। आशान्ति आशान्ति द्वयवाम श्रुति संसर्गात् द्रगयुत लवलैष्ट सरससैः शोषण मोहन संदीपन तापन वादनान् यजेत क्रमश। तत्र आशान्ति द्वयम् अष्टुति सर्गान् द्रयुग तत्र द्रां द्रीं क्लीं ब्लूं स्तः एवं शोषण मोहन संदीपन तापन मादन य बाणाः सन्ति मनोदस्य तानपि क्रमशः यजेत। अनंग रूपा सानंग मदना सानंग मनमद अनंग कुसुमानंग कुसुमातुर संयदा अनंग शिशिरानंग मेखला नंग दीपिता अंगाशा पालयोरमत बाणानंगा वृतीर्यते। तो एवं अनंग रूपा अनंग मदना मदना इत्यादीन् भगवतः कामस्य परितः एवं लिखित्वा ये तृतीय अंग अंगावृतीर्यजेत। आलिख्यात् कर्णिकायाम् अनलगुरुयुगे मारबीजं ससाध्यं तदरन्ध्रेष्वङ्गषट्कं बहिरपि गुणशो मारमाया त्रिवर्णः। माला मंत्रम दलाग्रे शपिगुह मुखशः तुघशः पार्थिवास्त्रिष्वनंगम कुर्याद् यंत्रम तदेतद् भुवनम विवशे ता कथा मानवेषु। तो अस्य एवं 2 लक्ष जपेन 12 लक्ष जपेन होमेन तर्पणादिभिः और मंडलम विलिख्य तत्र देवतानां तत्र देवीनां पूजनं विधाय तत्र भुवनमपि वशे तत्र स भ्रमेति त्रिलोकीमित्यति लघु त्रिलोकीमपि भ्रमेति रवीन्दुस्तनयुगाम्। अस्य कामकलायाः ध्यानेन ये भगवतः भगवत्याः महात्रिपुरसुन्दर्याः करुणया कामः भस्मीभूतः कामः पुनः उज्जीवितः। तो तेन सदैव भगवत्याः ये शरणागताः सन्ति तान् न बाधते। ये भगवत्याः प्रतीपाः सन्ति तान् प्रतिपदनात्यभीकाम् ते सर्वे बाह्य अविद्याकामकर्मचक्रेषु विनिक्षिप्यन्ते। प्रोक्तात् कामदेवाय विद्महे पुष्पवाणाय धीमहि तन्नो प्रचोदयात्। अनंग गायत्री। नत्यन्ते कामदेवाय चोक्त्वा सर्वजनं वदेत् प्रियायेति सर्वजन सम्मोहनाय च वीप्सयित्वा ज्वलपदं ज्वल ज्वल प्रज्वल प्रज्वल पुनः सर्वजनस्य हृदयं मम चेत्यतवशं मुक्त्वा कुरु इति अस्य विस्तारः वर्तते। अनंगरूपा इत्यादीनां षड्कोणं विलिख्य तत्र पंचबाणानाम् उल्लेखः और कन्निकायां तदनन्तरम् अनंग गायत्री इत्यस्य निरूपणं जातं। यंत्रे नतीयन्ते नती नमस्कारः कामदेवाय सर्वजनप्रियाय सर्वजन मनोहराय सर्वजन मोहन सम्मोहनाय अनेन मंत्रेण अष्टचत्वारिंशत् अक्षरमन्त्रेण भगवतः कामस्य वश्यं क्रियते। अस्मदादिभ्यस्तु प्रातःकाले नेत्रादि दन्तकाष्ठभक्षणसमये क्रियते। क्लीं सर्वजनमनोहराय क्लीं कामदेवाय सर्वजनमनोहराय स्वाहा अनेन मन्त्रेण दन्तानां शोधनं क्रियते। अत्र स्वतन्त्रोपास्तौ श्रीविद्याङ्गत्वेन एवमेव भवति। अत्र स्वतन्त्रोपास्तौ नत्यन्ते नमः ओम नमः कामदेवाय सर्वजनप्रियाय सर्वजनसम्मोहनाय ज्वल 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 प्रज्वल ज्वल ज्वल प्रज्वल प्रज्वल
सर्वजनस्य हृदयम् अवश्यं कुरु कुरु और अग्निप्रिया स्वाहा। तो एवं भवति कामदेवाय सर्वे नमः कामदेवाय सर्वे प्रियाय सर्वे मनोहराय ज्वल प्रज्वल प्रज्वल सर्वजनस्य हृदयम् अवश्यं कुरु कुरु स्वाहा इति अष्टचत्वारिंशदक्षरो मंत्रः। एवं इति यंत्रकृप्तकलशो बहुशः कथमं नरं न परिमोहयति रमदावनीश्वर सभानगरादिकम् अपीश्वरान् अपि वशीकुरुते। एवं यंत्रकृप्तकलशः यंत्रेण यंत्रं निर्माय पूर्वं षट्कोणयंत्रं निर्माय तस्य दिक्षु विदिक्षु ये कामस्य आयुधानां शराणां तेषां बीजमन्त्राणां उल्लेखः कृत्वा अनङ्गकुसुमा इत्यादि ष्टौ दिव्यः समर्च्य तस्य अभ्यन्तरे कर्णिकायां यदि कलशः स्थाप्यते तो तेन बहुशः कथमं नरं न परिहोयति। सर्वेपि जनाः ते तं दृष्ट्वा तं साधकं दृष्ट्वा व्यामुक्ताः भवति। प्रमदावनीश्वर सभा नगरादिकमीश्वरानपि वशी प्रमदा वन वन वनीश्वरा वन प्रमदा अवनीश्वरः अवनीश्वरः दे राजानः सभा नगर इत्यादिकम् ईश्वरानपि नगरादिकम् और ईश्वरं साक्षात् ईश्वरम् अपि वशीकर्तुं तस्य अस्य साधकस्य कामबीजस्य साधकस्य सामर्थ्यं जायते। देवीमाहात्म्यस्य बहु अस्य कथा वर्तते। देवी भगवते कश्चित् स्तुबलः कश्चित् दम्भः कश्चित् मूकः मूकः कस्यचित् बालकः आसीत् ब्राह्मणबालकः क्षत्रियबालकः वा क्षत्रियबालकः तेन कश्चित् अमुकः क्लीबः क्लीबः इति शृण्वन् सत्तेन क्ली क्ली इति अधिगत् तमेव दिव्याः मन्त्रं बिन्दुम् और अर्थं विना अपि उच्चारयन् तस्योपरि दिव्या प्रसादः जातः। सा क्वचित् स्वयंवरे केनचित् हस्तिना तस्यैव गले पुष्पमाला निक्षिप्ता तु राजपीठे उपावेशिता। तदनन्तरं युद्धकाले स्वयं भगवती एकलः युद्धं गच्छन् आसीत्। भगवत्याः सर्वेपि रिपवः परामुखीकृता सर्वेपि एकलेनैव तेन सर्वे अपात्। देवी महात्म्यस्य देवी भागवते अस्य बहु कथा वर्तते। अस्य बीजस्य मोक्षशास्त्रेषु वर्तते यन्नित्येदा तद्वर्तते या मात्रा त्रपुशीलता तनुरसत्तन्तुत्थिति स्पर्धिनी वाग्बीजे प्रथमे स्थिता तव सदा तामन्महे ते वयं शक्तिः कुण्डलिनीति विश्वजननव्यापारबद्धोद्यमा ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भेरपकत्नराः। इत्थं कामकलायाः पुरा यत्प्रोक्तं भोगाय अपि मोक्षाय अपि कामकलायाः आराधना क्रियते। तो ये जगतः अर्थात् या कुण्डलिनी बीजम् अपि केषाञ्चित् मते कामकला एव वर्तते। इत्थं कामकलात्मिकां भगवती कामबीज एव कुण्डलिनी बीजं वर्तते। यतो हि लिप्यक्षरे तत्र कुण्डलाकृतया भवन्ति ककार लकार इत्यनेन त्रपुशीलता तनुलसत्तन्तोत्थिति स्पर्धिनी वाग्बीजे प्रथमे स्थिता तव सदा तामन्मये ते वयं शक्तिः कुण्डलिनीति विश्वजननव्यापारबद्धोद्यम। सा शक्तिः इच्छाशक्तिः कुण्डलिनी ये मूलाधारे योगी भी या उपास्यते आराध्यते कुण्डलिनी शक्ति कुण्डलिनी विश्वजनन व्यापारबद्धोद्यम। यदि शिक्षोन्मेषः न स्यात् दृष्टिः कुतस्मात् स्यात् तो स एव शिक्षोन्मेषः तत्र सृष्ट्यादि प्रसरहेतुः वर्तते। स च शिक्षोन्मेषः भवति कामकलात्मकः। शिवदृष्टि इत्यस्मिन् अस्माभिरधीतं स्वेच्छाया प्रथमा त्रुटिः ज्ञानेच्छा क्रिया इत्यादीनां दरदर्शने द्रुतपाठावसरे चरमधातु विसर्गे और अतीव भीतः त्रस्त वित्रस्तावस्थायां और अतीव प्रहृष्टः अतिकुल्थ प्रहृष्टो वा किं करोमि इति वा मृशन् धावन् वा यत्पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः इत्यस्ता स्वेच्छाया प्रथमा त्रुटिः। या प्रथमा त्रुटिः सृष्टोन्वेषः वर्तते या सृष्टुः
सृष्टौ सृष्टिकर्मणि या यत् या इच्छाशक्तिः प्रेरिका सा एव इच्छाशक्तिः सृष्टिं व्याप्नोति। तो तस्याः हृदये इच्छाया प्रथमा त्रुटिः। एतासु अवस्थासु कदाचित् सर्वथा द्रुतपाठेऽपि अस्माभिः बहुवारं एवम् अनुभूतं। द्रुतपाठे कश्चित् सप्तशत्याः वा सहस्रनामनां वा द्रुतपाठे हृदये ज्ञानेच्छाक्रियाणाम् ऐकलोल्यं भवति और तत्र इच्छाया प्रथमा त्रुटिः आविर्भवति। अतएव जगद्व्यापारबद्धोद्यम सर्वो जनाः इच्छया प्रेरिताः स्वस्वव्यापारे प्रवर्तते व्यापारबद्धोद्यता ज्ञात्वेत्थं यदि एवं गुरुमुखात् आचार्यमुखात् एवं कामकलायाः पारमार्थिकं रहस्यं जानीयात् न स्पृशन्ति जननी गर्भेरवकत्वं न। यथा पुरा ये बुभुक्षा आसीत् यत् दिदृक्षा आसीत् बहिर्मुखेषु विषेन्द्रियसन्निकर्षजन्येषु या प्रवृत्तिः आसीत् सा सर्वा इच्छाशक्त्याः ऐकलोल्यं प्राप्य उन्मुखा भवति। अर्थात् तेन सा एव बहिर्मुखप्रसरहेत्वी इच्छाशक्तिरेव अन्तः स्पन्द रूपा सती मोक्षाय भवति। ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भेरवकत्वं नर। अर्थात् ते केवलेन मुक्ताः भवन्ति। इच्छा विशुद्ध वासनया शुद्ध वासनया तेषां स्वमहिम्नि अवस्थानं भवति। आनन्दम् आनन्दं विषयेन्द्रियसन्निकर्षजन्यम् आनन्दं विहाय ते परमानन्दे निमग्नाः जायन्ते। तेषां पुनः मोक्षः न भवति। ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भेरवकत्वं नर। तत्र केवलं वश्यमेव अस्य फलं नास्ति किन्तु मोहनम् अपि वर्तते। वक्ष्ये विधानं मन्यत् मनोभवस्य मोहनं जगतः येनार्जितस्तदेवो वाञ्छितमखिलं करोति मन्त्रविदाम्। एतावता वशीकरणं जगदवश्यं तदनन्तरं मोक्षाय येनार्चितस्तदेवो वाञ्छितमखिलं करोति। अमृतोद्भवो मकरकेतनः संकल्पजन्मा। आचार्य ध्वनिर्नायाति। इदानीं श्रूयते।
एवम् आचार्य इदानीम् आयाति सम्यक् आयाति। अच्छा जी। तो ज्ञात्वेत्थं मोहनम तत्र मुख्यम तो अस्य ज्ञात्वेत्थं पुनः स्पृशन्ति जननी गर्भेरवकत्वं नर। आयुर्वेदे भी वर्ते औषधम विषम औषधम। आयुर्वेदे औषधम विषम औषधम औषधम विषम यदि विषस्य औषधरूपेण विषस्य सेवनम् एव क्रियते तेन विषः प्रशमति। एवमेव लौकिक ऐहिक ऐषणानां प्रशमनार्थं पारमार्थिकं पारमार्थिकी ऐषणा यदि प्राप्यते तो तर्हि तेन ये अवरा ऐषणा प्रशाम्यते। मोक्ष एव ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भैरवकत्वं नरा अर्थ मोक्ष एव अस्य मुख्यं फलम्। मोहनम और वशीकरणम अवांतर फलम। ससंक्षोभम नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवि हिंदुस्तान युगा। अस्य कामकलायाः उपासकस्य भगवता शंकराचार्यवर्येण ये परमार्थसारः अपि आद्यशंकराचार्य कृतिरेव तावत् किन्तु सौन्दर्यलहर्यां प्रोक्तं यः कामकलायाः उपासकः योषितादीनां चेतांसि भ्रामयति इति अति लघुम् अस्य तुच्छं फल्गुफलप्वर्तते। त्रिलोकीमप्याशु भ्रमयति रवि इन्दुस्तनयुगां त्रिलोकीमपि चालयितुं यत् ग्रहनक्षत्र इत्यादीनां कालस्य लवनिमेष त्रुटि इत्यादि रूपेण सम्पूर्णं विश्वजातं सस्पन्दमानो स्वस्वव्यापारे प्रवृत्तः तत् ब्रह्माण्डव्यापिन्याः बहुनि कामकलाया एव एवं भवति। ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानां सर्वभूतानि यन्त्रारूढानि मायया स्वमायया इच्छा शक्ति रूप स्वातंत्र्य शक्तिया प्रेरिताः अंतर्यामी ईश्वरः सर्वेषां हृदये अंतःकरणे स्थितः सन् ससर्वान् स्वस्वव्यापारे ज्ञानेच्छाक्रिया इत्यादि तारतम्येन तत्तद्विषयेषु स्वस्वव्यापारे नियोजयति। तो अत्र अरुणतर अस्य ध्यानं कथं स्यात् यदि मोहनार्थं वशीकरणं प्रोक्तं मोक्षाय तत्र प्रोक्तम् ऐहिकम् आमुष्मिकम् अपि प्रथमे कस्मिन् दशमे अष्टमे वा श्लोके और अमृतोद्भवो मकरकैतनः अरुणतरवसन माल्यानुगन्धाभरणलेपम् इक्षुशरासनधरन् न्यस्त शरबीजदेवो ध्यायेदात्मानम् अंगजं रुचिरम्। तो तत्र प्रणवेन ऐक्यं श्रीचक्रार्चनेभिः इत्थम् अनिशम् अहर्निशम् आत्मानं कामकलात्मकं ध्यायेत और पराबीजम हृदय प्रसादम हृदय रूपेण ध्यायेत ध्यायन् जीवन मुक्तः सन् कृतकृत्यः सन् यथा सुखं विहरेत्। तो अहर्निशम् आत्मानं कामकलात्मकं ध्यायेत इति श्रीविद्या साधने अनिवार्यम्। इहापि अरुणतरवसनमाल्य निर्वाणभरण भिक्षुसार शरासनधरम् आत्मानम् अंगजम् आत्मानम् अंगजम् आत्मानम् एवं विधम ध्यायेत। रुचिरम अंगजम आत्मानं ध्यायेत। आवरणे किम अंगबाणावृतिरूर्धम पूज्या षोडश शक्तयः युवती विप्रलम्भा च ज्योत्स्ना सुप्रभुर्मदद्रवा सुरदा वारुणीलोला गांधी सौदामनी तथा कामच्छन्ना चंद्रलेखा शुकी च मदनाह्वया योनिरमायावती चेति शक्तयस्युर्मनोभवः। तो एताम् बाणावृताः तत्र युवत्यै प्रलम्बायै ज्योत्स्नायै सुप्रभे मतद्रवायै सुरदायै तो एतासाम् आभिः शक्तिभिः परिवृताः भगवान कामदेवः ध्यायते अर्च्यते च। ये सुरदा वारुणी इत्यादयः
इत्यादयः शक्तयः सन्ति। अनङ्गबाण इत्यादीनां शोकमोहविलास विभ्रम मदनातुरः अपत्रपः युवा कामी च्यूतपुष्पः रतिप्रियः ग्रीष्मः तपान्तः ऊर्जः हेमन्तः शिशिरो मदः चतुर्थ्यायाम् आवृतौ पूज्या स्युर्मार परिचारिकाः। आदौ युवशक्तयः तदनन्तरम् अस्य परितः परिचारिकाः। तत्र शोकाय मोहाय विलासाय अत्र हृल्लेखापूर्वमेव सर्वं करणीयम् इति विधानं वर्तते। पार्षदानि आदौ शक्तयः अमृतोद्भव इत्यादि शक्तयः, तदनन्तरं युवती विप्रलम्भा इत्यादि षोडशशक्तयः, षोडशशक्तीनां बहिरात् विप्रलम्भा ज्योत्स्ना शुभ्रो मदद्रवा इत्यादि परिचारिकाः, परिचारिकाणां बहिरात् शोकः मोहः विलासः विभ्रमः मदनातुरः ये भवन्ति मारपरिचारकाः। परिचारिका आदौ बाणस्य कामस्य मारस्य शक्तयः, तदनन्तरं बाणस्य परिचारिका शक्तयः परिचारिका, परिचारिकाणां बहिरावरणे अस्य चतुर्थे आवरणे मारस्य परिचारकाः। परभृतसारसौ चैव शुकमेधा मेघावयौ तथा अपाङ्गभूविलासौ च हावभावौ स्मरप्रिया। माधवी तदनन्तरं तस्य बहिः परिचारकाणां बहिर्भूते आवरणे अपाङ्गभ्रूविलास भाव भाव स्मरप्रिया माधवी मालती हरिणाक्षी मदोत्कटा एताश्च अमरहस्ताः स्युः, चामरहस्ताः चामरं बीजयन्ति स्युः पूज्याः कोणेषु सस्ते। सर्वापि कति जाता कति सन्ति चामरग्राहिण्यः शोका मोहा माधवी। अच्छा, षष्ठवें आवरणे परवृते सारस शुक मेघ अपांग भ्रुविलास हाव भाव, तदनन्तरं माधवी मालती हरिणा मदोत्कटा ये चतुर्षु स्थानेषु। इंद्राद्यै सप्तमी पूज्या स्मरार्चा विधिरीश्वरः ईदृशः ईदृशः मदन विधानमित्थं प्रोक्तं यूनेन पूजयेत् विधिना सतु सकल पूज्यो लोक पूज्यो भवेन् मनोज्ञश्च मंदिरं लक्ष्मण। तो तदनंतर षष्ठे आवरणे चतुर्षु कोणेषु चामरग्राहिण्याः चामरहस्ताः ये हरिणाक्षी मदोत्कटा माधवी मालती आसां शक्तीनां पूजनं क्रियते। सप्तमे आवरणे इंद्रादि दश दिक्पालानां यः एवं अनेन विधानेन मदन विधानं इत्थं प्रतिदिनं विधिपूर्वकं यः पूजनं करोति स समस्तलोकेषु पूज्यः भवति, मनोज्ञः सर्वेषां मनोज्ञः भवति, अतीव प्रियदर्शनः। मंदिरं लक्ष्म्याः तस्य गृहे प्रसेवकी वा सर्वत्र लक्ष्मी निवसति। विलसदहंकार तनुर्मनः शिवो विभ्राम्यास्पदी भूयः। अच्छा, ये जो ज्यादा इंद्राग्नि इत्यादि कामस्य विलसदहंकार तनुर्मनः शिवो विलसदहंकार तनुरिति समनी पर्यन्तं व्याप्यहंकार तनु समनीस्थ क्रियाशक्त्यात्मक सूर्य शरीरस्थ इत्यर्थः। विलसदहंकार तनुर्मनः शिवो विभ्रमास्पदी भूतः बुद्धिशरीरां नारीं नरः बुद्धिशरीरां नारीं नरः सदा चित्त योनिमधिगच्छेत। सदा चित्त योनिं बुद्धिशरीरां नारीं अधिगच्छेत। यत्र शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनगम् अतः शेषशेषी इत्येवं साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो इत्येव अस्य निगूढोऽभिप्रायः इत्येव वर्तते। इति मदन योग कृत्यायो रमये नित्यशो निजां वनितां स तु भुक्तिमुक्तिकामी वनिता जनहृदय मोहनो भवति। यह गृहस्थ धर्मे एवं मदन योग कृत्या मदन योगं विनियुज्य यह गृहस्थ धर्मम् आचरते यह सब
ते सब भोगमपि प्राप्नोति, मोक्षमपि प्राप्नोति और वनिता जन हृदय मोहनो भवति। सर्वापि महिलादयः महिलानां स अतीव प्रियदर्शनः जायते। आत्मानं मदनं ध्यायेत् आशुषुक्षणिरूपकम्। आशुषुक्षणिः अग्निः। आशुषुक्षणि अग्निरेव भवति। एवम् आचार्य एवम्। आशुषुक्षणिः आत्मानं मदनं ध्यायेत्। आत्मानं कामकलात्मकं ध्यायन् आशुषुक्षणिरूपम् अग्निरूपं ध्यायेत्। तद्बीजाग्रं शिवज्वालातनुं तन्वीतनुं तदा सुधामयीं च तद्योनिं नवनीतमयीं स्मरेत् सङ्गच्छेद् शिवज्वालालीनं तद्हृदयादिकम्। तो एवं आत्मनः कामकलारूपस्य ध्यानं कथं भवति इति मदनं मदनबीजात्मकम् इत्यर्थः। मदनाकारम् इति च अर्थः। तद्बीजाधं मदनबीजाधं बिन्दुरूपं शिवज्वालानलतनुं लिङ्गलक्षणज्वाला शरीरं ध्यायेत्। तन्वीतनुं पत्नी शरीरं सुधामयीं चन्द्रमयीं ध्यायेत्। शिवज्वालालीढं तद्हृदयादिकं तथा तो आलिङ्गेदग्निसंस्पर्शद्रुतं तदुरूपतामृतं रसनशिखाया आकर्षयेत् तदन्तररसनामृतं कुसुमास्त्र्याध्या बाहवो स्पृशेत् कररुहैरपि हानिञ्च कुर्यात् जीवस्य मन्त्री विशदमानसा रतावतो धूमधोद्धुकर्मेणैवं समाहिता निजां प्रियां भजे देवं समार शर्वे फला छायेवानुगता तस्य भवेदैव भवान्तरे। यह एवं विध्यौ एवं अनया विधिना या गृहस्थ धर्मम् आचरति तस्य स्त्री सदैव तस्य अनुगामिनी भवति और भवान्तरे अन्यत जन्मान्तरेपि सा तस्यैव तमेव अनुधावति तमेव अनुगच्छति। स्वाद्याख्या कामवर्णे प्रतिपुतिरसत् कर्णिकं पत्रराजये। आदमे धर्मार्थ काम मोक्ष चतुर्षु एव यदा अस्माभिः संकल्पे क्रियते चतुर्विध पुरुषार्थ सिद्ध्यर्थम तत्र धर्मार्थ काम मोक्ष एतेषां सिद्ध्यर्थम एवं मंत्राणां विनियोगः विधीयते। तत्र अर्थः श्रीचक्र तत्र श्रियः आराधनायाम् अर्थः गणपति आराधनया धर्मः और अस्य कामकलायाः कामबीजस्य आराधनेन भवति कामः और प्रणवादि येषां मंत्राणां गायत्री प्रणव इत्यादि सात्विकानां मंत्राणां जपेन अर्थभावनया भवति मोक्षः। तो एवं आगमशास्त्रस्य परिशीलनेन धर्मार्थ काम मोक्ष सर्वेषामेव प्राप्तिर्भवति। पत्रराजतारार्थिकपक्षाष्ट ऋतुगण्डान्तान्तराक्षाढ्यम्। हानिं न कुर्यात् जीवस्य इति सहसा हानिं न कुर्यात् देवस्य ये जातम् तो प्रयोगयन्त्रम् अस्य कामस्य आकर्षणयन्त्रं वर्तते। साध्य तारः ओंकारः ईकारः ऋत्विक भवति षोडशस्वराः षोडशवृत्तयः भवन्ति अतः षोडशस्वराः ऋत्विक्। पक्षः पञ्चदशस्वराः ज्याष्टादशो मकारः जवर्गस्य अष्टादशमः मकारः समिदेकविंशवर्णः ङकारः ऋतुः षष्ठस्वरः गण्डान्ता ईकारः गान्तो खकारः एतान् पत्रेषु विलिख्येत। ऐं दं ईं अह अं मं। तो एवं ये मंत्रः भवति पत्रेषु लिखेत् आशाशूलाङ्कितम् इति पत्राग्रेषु त्रिशूलान् रचयेत् इति सम्यग् इति यन्त्रतयादिकं सूचितम्। मन्मथ मंत्र प्रयोगः हंसारूढ़ो हकारः मदनस्त्रैलोक्यक्षोभको भवेदाशु हकार सकार पुटितः क्लींकार पुटितः मंत्रः
रंजनकृत स्यात् जीवोपीतस्तथा आयुषे सस्त हंसारूढ़ो मदनः अर्थात हकारयुक्तः सकारयुक्तः क्लीं बीजः त्रैलोक्यशोभकः भवति तस्य तारयुजा त्वमगुना अमुनाग्नौ तारयुजा अर्थात द्वितारेण तारयुगेन यद्वा तारयुगा तु अमुनाग्नौ उत्वा सम्पादितेन आज्येन प्रणवपूर्वकम् अनेन हकार सकार लकार ककार लकार ईंकार अग्रे जुंसा इत्यनेन पुटितः मन्त्रः भवति आयुष्काम आयुष्यै तारयुज ईकार एव भवति यद्वा ईं क्लीं ओं क्लीं इत्यादि एभ्यः पुटितं स्वाहान्तेन आहुतिः दत्वा नहीं अनेन कर्णिकामध्ये यस्य कस्यापि नाम इति लिखित्वा शक्तिप्रणवबीजेन पुटितम् ईंकारेण पुटितम् ईं ॐ ईं पाम ईम इत्यादि लिखित्वा तदनन्तरम् ईम ऋत्विक आह और पक्ष मम रीम ओ ए श एतान् लिखित्वा तत्र त्रिशूलेषु कर्णिकां दत्त्वा ये त्रिशूल सदृशं निर्माय दत्यक्ताभिर्जुहुयात् लाजाभिः दत्यक्ताभिः कन्यकां समाकाङ्क्षन् ये विवक्षन् यदि कन्या सम्यक् न मिलति कन्या न मिलति विवाह न भवति तो अनेन कन्यकां समाकाङ्क्षन् दत्यक्ताभिः लाजाभिः जुह्यात् और कन्या भी वरम लभते विधिना नित्यानुरक्तम अनेनैव विधिना यदि कन्या भी अनुतिष्ठेत तर्हि सापि वरं लभते अभिनवैषु वनोभिरशो गजै दधियुतैर्विहिता हवनक्रिया परमवश्यकरी परिकाङ्क्षिताम् अभिवहेदचिरादिव कन्यका तो अचिरादिव तस्य ये विवक्षन् यह एवं विधम् अनुतिष्ठति तस्य सत्यः एव कन्या वधू प्राप्तिर्भवति अवेष्टदायि स्मरणात् अपि स्मरस्तदा जपाद अर्चनया विशेषतः प्रसादतोऽस्याखिल लोकवर्तिनः चिरायवश्याश्च भवन्ति मंत्रिणः एवं यह मंत्रम् अनुतिष्ठति तस्य सर्वापि ये वशाः भवन्ति इदानीं कृष्णमन्त्रस्य आदौ मन्मथमन्त्रस्य मन्मथमन्त्र कृष्ण एव अस्यापि ये आगम भक्तिशास्त्रेषु वंशी कलम किल हरे सखि सिद्धवीर्यः वंशी कलम किल हरे सखि सिद्धवीर्यः वंशी कलम किल हरे सखि सिद्धवीर्यः वस्तु स्वभाव परिवृत्ति करो ही मंत्र तो अस्मिन् ककार लकार ईंकार इत्यस्य एतेषाम् अवयवानाम् अस्मिन् श्लोके उत्थारः भवति भगवती अपि पुंरूपा कृष्ण विग्रह वर्तते मन्मथः अपि भगवत्याः अनुचरः मन्मथः अपि भगवान् कृष्ण एव साक्षात् मन्मथः अतएव भगवतः आराधना अपि अनेनैव बीजमन्त्रेण भवति भगवतः कृष्णस्य बीजमन्त्रम् अपि मादनबीज एव वर्तते कृन्दा मध्यगताश्नाय गोत्यर्णा यल्लमध्यगाः गोपीजनवकारास्युर् भायस्वाहा स्मरादिका अत्र कृष्णाय अस्य मन्त्रः भवति कृष्णाय कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा कृष्णमन्त्रमपि अनेनैव तत्र आदौ काममन्त्रं लिखित्वा ग्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा अस्य 40तमे तमेन श्लोकेन अस्य उद्धारः भवति कृन्दा मध्यगता क्री अर्थात
ता इति मध्यगता क्षणाय अर्थात कृष्णाय तत्र गोव्यर्ण यल्ल मध्यग गो गो विकारः तदनन्तरम् अन्धा गो गोविन्दाय गोपीजन वकारः गोपीजन वकारास्युर्भाय वल्लभाय वकारः गोपीजन वकारः यरलव लकारः वल्लभाः गोपीजन वल्लभाय स्वाहा स्मरादिकाः स्मराः क्लीं पूर्वकम् तो एवं क्लीं कृष्णाय गोपीजन वल्लभ कृष्णाय गोविन्दाय गोपीजन वल्लभाय स्वाहा इति मन्त्रस्य उद्धारः भवति मूलमन्त्रस्य नारद ऋषिः गायत्री छन्दः कृष्णः देवता तस्य अङ्गविधिः मूलमन्त्रचतुर्वर्णेन तत् कृष्णाय अंगुष्ठाभ्यां नमः कृष्णाय हृदयाय नमो गोविन्दाय श्रीशे स्वाहा गोपीजनवल्लभाय शिखाय वश गोपीजन शिखाय वश वल्लभाय कवचाय कृष्ण ध्यानम् ये मंत्रः अस्य ध्यानम् अव्यात मीलत कलापद्युतिरहित रहित हरिः रहित द्युतिरहि द्युतिरहि पुं पिच्छलो लसत केशजालो अव्यात मौलत कलापत द्युतिकर अहिरिभुः मयूरः तस्य पिच्छः मयूरपिच्छेन उल्लसत केशपाशजालः केशपाशजालः खचितेन मयूरपिच्छेन अतीव उल्लसति शोभायमानः भवति यस्य तादृशः भगवान् कृष्णः अस्मदादीन् अव्यात् अस्माकं रक्षां कुर्यात् गोपी नेत्रोत बलाराधित ललितवपुर गोप गोवृंदवीता तो गोप्यै गोप गोभिः गोपी गोपी गोपालेभ्यः और गोपी नेत्रोत्पलाराधित ललित गोपीभिः किं भवति प्रीत्युत्फुल्ल विलोचनाभिः गोपीभिः स्वदृगाङ्गपातेन अर्थात प्रणयः यदा पूजां दधुः किं वर्तते पूजां दधुः प्रणयावलोकै पूजां दधुः विरचितै प्रणयावलोकै प्रणयावलोकेन तिरश्चीनैः और प्रीत्युत्फुल्ल विलोचनानां कृपा कटाक्ष विमोक्षणेन गोप्यः आराधयन्ति गोपी नेत्रोत्पल आराधित ललितवपु तेन आराधित अतीव ललितवपुः अतीव सुकुमारः शरीरं यस्य तादृशः भगवान् श्रीकृष्णः गोपवीतः गोपीवृन्दगीता गोभ्यः गोन गवां वृन्देन परिवृतः गोपालानां वृन्देन परिवृतः और गोपी अर्थात गोपीनां सखीनां वृन्देन अपि परिवीतः एवं भगवतः यदि कृष्णाय गोपीजनवल्लभाय कृष्णाय गोविन्दाय गोपीजनवल्लभाय इति मन्त्रस्य अनुष्ठानसमये जपादिसमये भगवता एवं विधध्यानं क्रियते श्रीमद्भद्रारविन्द प्रतिहसित शशाङ्काकृति पीतवासः शशाङ्काकृतिः प्रतिहस्यते मुखकान्ति छटा छटा छटया मुखकान्ति छटाभिः शशाङ्कः चन्द्रमा उपहस्यते चन्द्रमा चन्द्रमसः लावण्यं तिरस्कारिणा मुखकान्तिना सर्वे तत्र भगवान् भगवतः दीप्तिः तत्र अतीव शोभायमाना वर्तते पीतवासः पीतवासांसि पीतोत्तरीयं धारयन् देवौसौ वैणवाद्य क्षपितजनधृतिः देवकी नन्दनो वः इत्यस्य अव्यातित्यनेन अन्वयः देवौसौ वेणुवाद्य क्षपितजनधृतिः अत्र वेणुवादेन जनानां धैर्यं क्षपयते आकर्ण्यवेणुरणितं सह कृष्णसारा किं भवति आकर्ण्यवेणुरणितं किं वर्तते रामसलायिजी उत्तभितैः आकर्ण्यवेणुरणितं सह कृष्णसारा जी पूजां तदुव्यचतां प्रणयावलोकि प्रणयावलोके तो वेणुवादन वादनेन जनानां धृति क्षपयति ये कृष्ण काव्यामृते लिख्यते
रामचंद्र शर्मा वागा एवम् आचार्य। तदेव लीला मुरलीरवामृतं समाधि विघ्नाय कदा नु मे भवे। कश्चित् योगी भगवतः श्रीकृष्णस्य श्रीकृष्णम् अभ्यर्थयति इति लीला मुरली रवामृतं रवामृतेन रवामृतम् आकर्ण्य समाधि मम समाधौ विघ्नं कदा भवेत् सत्यम् आचार्य। तदा समाधानम् अपि न इच्छति। किं वर्तते, एकः श्लोकः मधुसूदनस्वामिना वर्तते। किं वर्तते, योगाध्यानवशीकृतेन मनसा यन्निर्गुणं निष्कलं ज्योतिः कश्चन निर्गुणं पश्यन्ति पश्यन्तु ते अस्माकं तु तदेव लोचन चमत्काराय भूया चिरं कालिन्दी पुलनेषु यत्किमपि तन्नीलं महोदा। आचार्य। अत्र गोपीनेतोत्पलाराधित ललित वपुरु गोप गोवृन्दवीतः भगवन्तं ध्यायेत्। यदि अस्य अष्टादशाक्षरस्य मन्त्रस्य अनुष्ठानं क्रियते तो देवौसौ वेणुवाद्य क्षपित वेणुवादनेन क्षपित जनधृतिः। तत्र वेणुवादनेन जनानां धैर्यम् अर्थात् सर्वेपि तत्र आलक्ष्य किम् आकर्ण्य वेणु आकर्ण्य किं वर्तते, रासपञ्चाध्याय्यां वर्तते आजग्मुनन्योन्यमलक्षितोद्यमा सतत्र कान्तो जवलोलकुण्डलाः। वेणुनादम् आकर्ण्य सर्वेषां धैर्यस्य क्षपणं भवति। क्षपितजनधृतिः वेणुवादनेन जनानां येन धैर्यं क्षपितम्। अधीरा भगवतः सान्निध्यं दर्शनस्पर्शन इत्यादीनां कृते सर्वेपि जनाः व्यग्राः अधीराः सन्तः धावमानाः रासमण्डले आगच्छन्ति। तादृशः भगवान् देवकीनन्दनः वः भवदादीनाम् अप्यात् रक्षां करोतु। सुरजिद्विहिते दुपीठवर्ये दिनशोनन्दसुतः समर्चनीयः अंगाशेट वज्राति परिपूज्य च पायसेन सुसितेन। तत्र सुरजिद विहिते दुपीठवर्ये सुरजिद विहिते सुरजिद तत्र पीठः वर्तते। अत्र मुरजित विहिते पीठवर्ये वर्तते। सुर नहीं, मुरजित विहिते तु पीठवर्ये। विहित पीठे भगवन्तम् आराध्य वत्र श्रीकृष्णयामले और अन्यत्र श्रीकृष्णयामले और तत्र ब्रह्मसंहितायाम् अस्य यन्त्रं भिन्नं भिन्नं वर्तते। तथापि अत्र विहिते विहिते यन्त्रे यस्य गुरुक्रमात् यादृशं यन्त्रं यादृशं मण्डलं प्राप्यते तेन तस्मिन् पीठवर्ये दिनशः प्रतिदिनं नन्दसुताः भगवतः श्रीकृष्णस्य अर्चना विधेया। अंगाषेड वज्राद्यैः षेड् अंगानि तत्र वज्र इत्यादीनां अंगाषेड अंगाषेड् यंगवीनम् गोविंदम अंगाषेड वज्र अशेष वज्राद्यैः परिपूज्य सुमितेन तत्र अंगादिभ्यः वज्रादि अंगेभ्यः परिपूज्य अंगाशेड वज्राद्यैः परिपूज्य नवनीत कदली इत्यादिभिः परिपूज्य पायसेन सुसितेन हय्यंगवीन कदली गोविंदम अंगाशेड वज्राद्यैः परिपूज्य। ये अंगाशेड इति स्पष्टं नास्ति।
अंगाशेट अर्थात अत्र ये किं दिक्पालानाम् अत्र संकेतं वर्तते। जुह्या दुग्धहविर्विमलैः सर्वैः सितोद्बले वैते अय्यंगवीन कदली फल दधिभिः प्रीणये च गोविंद यत यस्य देवतायाः यत् भक्षं भवति तत्समर्प्य स प्रसीदति एवं प्रीणये च जुहिदात् दुग्ध हविर्भिर विमलये जपं विधाय पूजनं विधाय मण्डलोपरि यथोक्त मण्डलोपरि तदनन्तरं नैवेद्यादिकं समर्प्य तदनन्तरं जपं कुर्यात् होमं कुर्यात् दुग्ध हविर्भिः विमलैः सर्पैः कृतेन सितोपलोपलक्ष्यते सित श्वेतपद्मैः श्वेतपद्म उपैतैः अनेन मन्त्रेण कृष्णाय गोविंदाय गोपीजनवल्लभाय इति मंत्रेण होमं कुर्यात् इष्टां तुष्टो लक्ष्मीं समावहेत् सत्य एव गोविंद तो एवं इष्टाः एवं यजनादिभिः परितुष्टः भगवान् गोविन्दः लक्ष्मी इत्यादि सद्यः एव समाहवति तत्र भक्तिलक्ष्मी अपि भवति लक्ष्मीनां केवलं द्रव्यम् एव लक्ष्मी न भवति तत्र योगलक्ष्मी भक्तिलक्ष्मी भवति भक्तिलक्ष्म्यापि सद्य एव गोविंद बालं नीलाम्बुदाभं नवमणिविरणत् किङ्किणी जालवत्तश्रेणी जङ्घान्तयुगमं विपुलरुननघक्प्रोल्लसदकण्ठभूषं पुल्लाम्बोजाभवक्तं हतशकटपत हतशकटपतत्पूतनाद्यं प्रसन्नं गोविन्दं वन्दिते त्रात्यमरवरवनं पूजयेत् वासरागो श्वः भूते प्रातःकाले एवं यः अष्टादशाक्षरमन्त्रस्य जपोपास्तौ निरतः तेन किं करणीयं श्वः भूते भगवतः श्रीकृष्णस्य एवं विधं ध्यानं कुर्यात् बालं बालरूपं ध्यात्वा नीलाम्बुदावं नील अम्बुद मेघसदृशं नीलवर्णं नवमणिविरणत् नवमणिभिः नवमणिः संख्या नवमणि द्विगुः समासः नवमणिभिः तत्र इन्द्र वैडूर्य पुष्पराग पद्मराग हरिनील विद्रुम इत्यादिभिः मुक्ता वज्र इत्यादि मणिभिः नवमणिभिः या किङ्किणी जालं करघनी इति निर्मितं तस्य तत्र रणत् विरणत् रणरणं तत्र ध्वनिः रणत् अर्थात् ध्वनिं कुर्वती किङ्किणीं धारयन्तं भगवतः पालरूपं ध्यायेत् पथश्रोणी जङ्घान्तयुगमो तो जङ्घापर्यन्तं तत्र नवमणि इत्यादि किङ्किणी नवमणि रचितेन जालेन तत्र श्रोणी गुह्यदेशं जङ्घापर्यन्तं सर्वं परिवीतं वर्तते विपुलरुरुनखो विपुलरुरु नखप्रोलसतकण्ठभूषं विपुल उरुः अत्र विपुल कटिसूत्रं धारयन् मृगनख रुरु नाम कश्चित् मृगविशेषः यद्वा रुरु नाम कश्चित् सर्पादपि क्रूरसत्त्वविपेक्षया इति श्रीमद्भागवते लिखितं तेनैव रौरवम् इति तस्य नाम भवति तो तत्रत्यः रुरु नाम जन्तुविशेषः तस्य नखेभ्यः कण्ठम् अतीव शोभायमानं यस्य वर्तते तादृशं भगवतः बालस्वरूपं ध्यायेत् तदानीं वासरादौ श्वः भूते प्रातःकाले फुल्लाम्भोजाभवक्त्रं भगवता मुखचन्द्रम् उत्फुल्लकमलसदृशं वर्तते हतशकटपतत् पूतनाद्यं प्रसन्नं तो मुखम् अतीव प्रसन्नता बालकाः अभीष्टं साधयित्वा अतीव प्रहृष्यन्ति कूर्दन्ति भूर्दन्ति एवं हसन्ति च एवमेव हतशकटपतत् यदानीं पादप्रहारेण शकटासुरः शकटः भग्नः यदानीं पूतना मारिताः तेन पूतनायाः मरणेन शकटस्य निपातनेन भगवान् अतीव प्रसन्नः तो तादृशं प्रसन्नवदनं भगवन्तं गोविन्दं वासरादौ पूजयेत् ध्यायेदव वन्दितेन्द्रद्यमरवरमजम् इन्द्रादिभिः श्रेष्ठं
श्रेष्ठम अजम अर्थात वंदित इंद्रादि श्रेष्ठ देवेभ्यः यः वंदितः तादृशं भगवतः बालरूपं प्रातः काले अर्चयेत् ध्यायेत् पूजयति किल वन्यं देवैर्मुकुन्दं विकसितकरविन्दाभमिन्दीवराक्षं गोपी वृन्दवीतं जितरुपुनिवहं कुन्दमन्दारहासं नीलग्रीवाद्यपिच्छाकलनसुविलसतकुन्तलं भानुमन्तं देवं पीताम्बराढ्यं यजत च दिनशो मध्यमे नौ रमायै प्रातःकालीनं ध्यानं बालरूपं मध्याह्ने युवकरूप प्रौढरूप मध्याह्ने युवक तरुण रूप ओ बॉबी जी संधि जी स्वामी जी पठ्यताम् मन्यं देवैर्मुकुन्दं विकसितकरविन्दावमिन्धीवराक्षं गोपीवृन्दवीतं जितरूपिनिवहं कुन्दमन्दारहासम् गोपी वृन्दवीतं जितरिपुनिवहं कुन्दमन्दारहासं नीलग्रीवाग्रपिच्छाकलनसुविल विलसत्कुन्तलं भानुमन्तं देवं पीताम्बराढ्यं यजुतजदिनशो मध्यमेनोरमायै रमायै लक्ष्मी कामिनी दिनशः प्रतिदिनं मध्यमे आने मध्याह्नसन्ध्यायाः अनन्तरं देवम् एवं विधं रूपं भगवतः ध्यायेत् तत्र किं वर्तते सर्वेपि देवाः भगवतः वन्दनं कुर्वन्ति विकसितकरविन्दाभमिन्दीवराक्षं भगवतः कीदृशं देवं प्रणवन्ति यस्य विकसित कर बिन्दाभ विकसितक अरविन्दाभम् इन्दीवराक्षं यस्य नेत्रे विकसित कमल सदृशम् उत्फुल्लायमानाः सन्ति गोपीभ्यः गोपीभिः और गोपेभ्यः परिवीतं परितः परिवारितः जितरिपुनिर्वहं ये सर्वेपि रिपवः भवन्ति पूतनामारभ्य ये सर्वे रिपवः ये मारिता पूतनामारभ्य और गतिपर्यन्तं सर्वेपि शत्रवः येन विजिताः तादृशं भगवन्तं ध्यायेत् कुन्दमन्दारहासं यथा कुन्दमन्दारहासं कुन्द पुष्पस्य पङ्क्तयः इदानीं बालकानां मुखे शोभायमानाः भवन्ति वन्दे मुकुन्दमरविन्दतलायताक्षं कुन्देन्दुशङ्खदशनं शिशुगोपवेशम् ये शिशुगोपः प्रातःकालीन संध्यायां आराधते इदानीं तरुणः किशोरः मध्याह्नसन्ध्यायां नीलग्रीवाग्रपिच्छ नीलग्रीवः मयूरः तस्य पिच्छभागः तेन सुविलसतकुन्तलं यस्य केशकलापं शोभायमान केशकलापे अतीव शोभते तादृशं भानुमन्तं भानसूर्यवत् भ्राजमानं देवं पीताम्बराढ्यं पीताम्बरेण परिवीतं दिनशः प्रतिदिनम् अन्नः मध्यमे प्रतिदिनं मध्याह्ने लक्ष्मी कामनया एवं विधं देवं ध्यायेत् सायंकाले पठ्यताम् विक्रान्त्या ध्वस्तवैरी व्रजमजितमपास्तावने भारमाद्यैरावीतं नारदाद्ये मुनिवरनुदिनं तत्त्वनिर्णीतहेतु सायान्ने निर्मलं तं निरुपमोजरं पूजे नीलभासं मन्त्रीविश्वोदयस्थित्यपहरणपरं मुक्तिदं वासुदेवम् एवं भगवतः मुक्तिदं मोक्षस्वरूपं मोक्षद मुक्तिदं रूपं सायंकाले भजेत विक्रान्त्याधस्तवैः सत्पराक्रम सर्वेऽपि वैरिणः येन विध्वस्ताः अजितमपास्तावनी भारमाति अवनी भारः के आसन यदुकल भूभार राजप्रीतना भूभारायमान राजां या प्रीतना सेना सा च अन्योन्य स्वयं केचन मारिता अन्ये च केचन अन्योन्येन
ते सर्वे अन्योन्येन आभिमुखीकृत्य सर्वेभ्यः ते अन्योन्यं मारितवन्तः। तो एवं भूभारराजप्रतनाम अर्थात भार अवनीभारमाद्यैः आवीतम्। तत् सर्वैः यदानीं यद् यत् यस्य कामनया भगवान् यस्य निमित्तं भगवतः लीलावतारः अभूत्, ते सर्वे इदानीं भगवता निगृहीता। पूतनामारभ्य वज्रं विहाय सर्वेऽपि यादवाः यादवपर्यन्ताः इदानीं स्वस्थाः। तदानीं तदानीन्तनं ध्यानं सायङ्काले सायाह्ने तं ध्यायेत्। आवीतं नारदाति नारद अत्रि भृगु पुलह क्रतु अंगिरा इत्यादि मुनिभिः अनुदिनं तत्त्वनिर्णीतहेतौः तत्त्व भगवतः वस्तुतः यत्तत्त्वं वर्तते भगवत्तत्त्वं ये द्वादशे स्कन्धे भगवत्तत्त्वं यत् निर्णीतं तत् येन निर्णीतं यैः निर्णीतं तादृशैः नारदादिभिः मुनिभिः अनुदिनम् आवीतं परिवृतं सायाह्ने एवं इत्थं भूतं परमेश्वरं ध्यायेत्। निरुपमम् अजरं नीलाभासं नीलवर्णं निर्मलं भगवन्तं मन्त्री विश्वोदयस्थित्यपहरणपरं वासुदेवं मन्त्री कस्य अस्य मन्त्रस्य अनुष्ठानम् इदानीं क्रियते। अस्य मन्त्रस्य कृष्णाय वासुदेवाय कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इति मन्त्रस्य अनुष्ठानपरः सायङ्काले भगवतः श्रीकृष्णचन्द्रस्य एवं विधं ध्यानं कुर्यात्। कि पुनः कीदृशः विश्वोदयस्थित्यपहरणपरः भगवान् एव यतो वायुमान् भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति एवं विश्व जगज्जन्मादि हेतु भगवन्तं वासुदेवं सायाह्ने एवं इत्थम् एवं भगवतः एवं रूपं ध्याये ईदृशं रूपं ध्याये। त्रिकालमेवं परिचिन्त्य शार्ङ्गिणः त्रिकालमेवं परिचिन्त्य सारङ्गिणां प्रपूजयेद्यो मनुजो महामना सधर्ममर्थं ससुखं श्रियं परां वाप्य देहापदिमुक्तमाप्नुयात्। ग्रामं गच्छन् नगरमपि वा एवं प्रातःकाले प्रस्थाने सायङ्काले यथोक्तध्यानेन भगवतः शार्ङ्गिणः विष्णोः चिन्तनं कृत्वा यः एनं महामनाः मनुजः यः मनुष्यः मनुष्येषु अन्यतमः कृष्णाय गोविन्दाय मन्त्रम् अष्टादशाक्षरं मन्त्रं यः जपति तेन धर्मम् अपि प्राप्यते धर्तस्य धर्मवृद्धिर्भवति अर्थं प्राप्यते कामना च सुखं प्राप्नोति श्रियं परमश्रियम् अपि प्राप्नोति देहापदि मुक्तिमवाप्नुयात्। और देहापदि इदानीं मृदे सति तस्य मोक्षः अपि भवति। इह लोके सुखं भुक्त्वा अन्ते चापि परां गतिं प्राप्नोति। ग्रामं गच्छन् नगरमपि वा मन्त्रजापी मनुष्यो देवे सन्तं मोत्तर्पये दुग्धबुद्ध्या शुद्धैस्तोयै सतु बहुरसोपेतमाहारजातं पद्यान् नित्यं प्रचुरधधान्यानि कुशाद्दैर्मुकुन्दः। अच्छा एवं मंत्रस्य यः जापदः सब ग्रामे नगरे यः यदानीं गच्छेत् तदानीं देवेशं तं मुखमनुमुहुः तर्पयेत् दुग्धबुद्ध्या। दुग्धबुद्ध्या ये देवेशस्य भगवतः ये कृष्णचन्द्रस्य मुखं तर्पयेत् मनसा एव वस्तुतः वा यदि ग्रामे गच्छति ग्रामात् ग्रामान्तरं ग्रामात् नगरं गच्छति अन्यत्र वा यदानीं विप्रवासे यदानीं जनः स्थितः तदानीं भगवतः मुखं दुग्धबुद्ध्या तर्पयेत् वारं वारं तर्पयेत् मुखं तर्पयेत्। शुद्धैस्तूये स च बहुरसो प्रीतमाहारः जातं दद्यात् नित्यं प्रचुरधनान्यंशुकात्यै मुकुन्दः। तो तदानीं यदानीं ग्रामादिषु गच्छति नगरे गच्छति एवं दुग्धबुद्ध्या भगवतः मुखं तर्पयति तेन स किं भवति तद्यत्र क्वापि गच्छति यस्य कस्यापि आतिथेयस्य गृहे तत्र बहुरसोपेतम् अतीव शोभनं सुस्वादुव्यञ्जनानि प्राप्नोति।
प्रचुर धन धनांशुकाति मुकुंदः तं बहुरसपेतम् आहारं ददाति, बहुधनं ददाति, अन्य अंशुक इति वस्त्रादीनि अपि तेन प्राप्यते अनेन प्रयोगेन। भिक्षावृत्तिर्दिनमनुतमे एवं विचिन्त्यात्मरूपम्। कोपस्त्रीभ्यो मुहुरपहरन्तं मनोविसहैव लीलावृत्त्या ललितललितैश्चेष्टितैर्दुग्धसर्पे दध्यान्नाद्यन् स पुनर्मितामेति भिक्षां गृहेभ्यः। तो यदि भिक्षावृत्ति स्यात्, भिक्षावृत्ति ही भिक्षा यह भिक्षावृत्तिम् उपजीवते कः पटवः मनस्थाः यद्वा यतयः भिक्षावृत्ति ही यदि एवं आत्मरूपं विचिन्त्य आत्मानं भगवान् कृष्णरूपत्या स्वात्मानं परिभावयन् गोपस्त्रीभ्यः मुहुरपहरन्तं मनोभिः सहैव गोपस्त्रीभ्यः बारंबारं ये यस्य गोपीनां चेतांसि येन अतीव मनोहरेण अत ललित ललित रूपेण भावभंग्या यः चेतांसि अपहरति तादृशम् आत्मानं भावय गोपस्त्रीभ्यो मुहुरपहरन् तं मनोभिः सहैव लीलावृत्त्या। तो लीलावृत्ति ललित ललितैः शेषितैः दुग्धसर्पि। तो लीलावृत्तिर्भवति भगवतः श्रीकृष्णस्य ये रहस्य शास्त्रे एवं प्रोक्तम रामसुलाई महाभागा इति भगवतः चतुर्दश लीला आसन्। पूतना उद्धारम् आरभ्य व्रज कुञ्जस्य निकुञ्जस्य निवदनिकुञ्जस्य एवं त्रिसृषु एव कुञ्जेषु आहत्य 24 लीला आसन्। तो गोपीजनवल्लभः गोपीजन इत्यनेन प्रकृतिः 24 तत्वात्मिका प्रकृतिः निलदिश्यते। गोपीनां 24 तत्वात्मिका प्रकृतिः तेन गोपीजनवल्लभः तस्मिन् यः रमते गोपीजने तत्र तत्तत् अवच्छेदकत्वेन यद्वा तत्तत् व्यापकत्वेन षोडश प्रकृति पुरुषः पुरुषात्मना यः 24 तत्वात्मिकां प्रकृतिम् अनुगच्छति प्रकृतिं सेवते स भवति गोपीजनवल्लभः। तस्मै स्वाहा अर्थात सर्वस्वं यत्किमपि मम स्यात् तत्सर्वं तस्य। तो 24 लीलासु एकः भगवतः योगी लीला अपि वर्तते, भिक्षुलीला। एक कदाचित् किं वर्तते गोदनहार लीला वर्तते, एक चूड़ी इति विक्रेता लीला वर्तते, कदाचित् ये 24 लीलाः सन्ति आहत्य सहसा इदानीं न स्फुरति, किन्तु तासु लीलासु एकः योगी लीला वर्तते। तत्र भगवान् श्रीकृष्णः योगी रूपं धार्य भस्मत्रिपुण्ड्र अवधूतवेषं धृत्वा और गृहे गृहे भिक्षां मटते। तो लीलावृत्त्या ललित ललिते चेष्टितैर् यदि लीलावृत्त्या तर्हि अत्र लीलावृत्ति वस्तुतः भगवान् किं सुलभानि विश्वपदे ताम्बूलासव पुष्पाणि भगवतः नित्यतृप्तस्य कश्चित् भिक्षाटनादि और दधि चौर्यादि लीलायाः तत्र केवलं लीलावृत्ति एव तत् यतो हि मनाः मयि कृष्णे मनांसि निवेशयेयुः इति कृत्वा भगवतः सुखासीनेन बद्धपद्मासनेन और समाहित चित्तवृत्ता के मयि यस्य कस्यापि चित्तं येन केनापि स्वचित्तं आदातुं न शक्यते। अत एव लीलादिविधौ कस्मैचित् ईदृशी लीला रोचते कस्मैचित् न्या लीला रोचते तस्मात् केनापि उपायेन मनः कृष्णे निवेशयेत् इति कृत्वा भगवान् लीलावृत्त्या भिक्षावृत्तिम् अभिचरति। ललित ललितैश्चेष्टितैः जो ललित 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 चेष्टितैः लीलावृत्त्या भगवान् एवं वर्तमानः आत्मानम् एवं चिन्तयेत्। दुग्धसर्पी दध्यान्नाद्यं तद्दिनं सा पुनर अमितामेति भिक्षां गृहीणां गृहेभ्यः
अमितां भिक्षां पुष्कलं पर्याप्तं भिक्षां प्राप्नोति ललितैश्चेष्टितैः दुग्ध सर्पी दधिः अन्न इत्यादि पुष्कलं भिक्षां स तु भिक्षावृत्ति ब्रह्मचारी वा वनी वा यतिर्वा तद्दिनम् एवं विधं भगवन्तं ध्यायन् सुस्वादुभेक्ष्यं प्राप्नोति। ये तत्र शाद्वल जीवन लीलायाः फलं श्रीमद्भागवते एवं लिखितं। शाद्वल जीवले भगवतः सखा गोपालाः तत्र यज्ञपत्नीभ्यः किमपि याचयन्ति याचनाय गताः ताश्च यज्ञपत्न्यः बहुविधम् अन्नम् आदाय तत्र यत् भगवान् श्रीकृष्णः स्थितः तत्र आनीय सर्वेभ्यः समर्पितवत्यः। तो तद् अंशलीलायाः लीलामात्रस्य चिन्तनेनैव सुस्वादुव्यञ्जनं पुष्कलं भक्ष्यं प्राप्यते। तो भिक्षावृत्तिः एवं भगवतः ध्यानेन पुष्कलम् अन्नं प्राप्नोति। ध्यानी मन्त्री मन्त्रजापी च नित्यं यद्यद् वाञ्छन् तत्र तत्र प्रयाति। अग्रे पठ्यतां तत्तल्लब्ध्वा तत्तल्लब्ध्वा तत्र तत्र कामं प्रीतः क्रीडे देववन् मानुषेषु एवं देवपूजयन् मन्त्रमेनं जप्यान् मन्त्री सर्वलोकप्रिया स्यात् इष्टान् कामान् प्राप्त सम्पन्ननित्यं शुद्धं तत्परं कामभूया। ध्यानं कृत्वा कीदृशं ध्यानं प्रातःकाले पाशैषशिशु ध्यानं मध्याह्ने सर्वध्यानं सायाह्ने ये विजितपराक्रमेण सर्वेपि यदानीं भगवता निगृहीताः तदानीन्तनं ध्यानं कृत्वा ध्यानं मंत्री मंत्रजापी मंत्रम गोपालमंत्री यद्वा ये अत्र समापने काममन्त्रस्यपि अत्र मन्ये उल्लेखः भवितुमर्हति। मन्त्रजापि नित्यं यद्यद् वाञ्छन् तत्र तत्र प्रयाति। यद्यद् वाञ्छन् यं यं लोकं कामयते यं लोकं कामयते कामकामी तं लोकं प्राप्नुते तं च काम तं लोकं प्राप्नुते तं च काम तस्मात् यं लोकं प्राप्नुते आत्मज्ञः यं लोकम् इच्छति तं लोकं प्राप्नोति। तो एवं कृष्णं स्वात्मा भेदेन अभ्युपगच्छन् यः मन्त्रादिकं जपति स नित्यं यद्यद् कामं प्राप्नोति तत्तत् प्राप्नोति यं लोकम् इच्छति तं लोकं प्राप्नोति प्रयाति तत्तद् लब्ध्वा तत्र तत्तत् कामम् अवाप्य क्रीडेद्देवं देववत् मानुषेषु मनुष्येषु तत्र ऊर्ध्वोर्ध्वलोकेषु गत्वा यं लोकं मनसा संविभाति विशुद्धसत्त्वा कामयते याश्च कामान् तं लोकं प्राप्नुते तांश कामान् तस्मादात्मज्ञं यर्चयेत् भूतकामः। एवं उपनिषत्श्रुतिः वर्तते। तो अस्य कृष्णमन्त्रस्य उपासकाः शुद्धाशयः भवति। शुद्धसत्त्वः यं लोकं कामयते विशुद्धसत्त्वः यं लोकं कामयते तं लोकं नूनं प्राप्त तत्र तं लोकं प्राप्य ततः पुनः तथा भूलोकम् आगत्य स देववत् मानुषेषु क्रीडति। यथा स्वर्गात् आगतस्य लक्षणानि किं भवन्ति दानप्रसङ्गः मधुरा च वाणी ये किञ्चित् स्मर्यते दानप्रसङ्गः मधुरा च वाणी यह स्वर्गादागच्छति स सदैव दानशीलः और माधुर्यं तस्य वाचि माधुर्यं भवति वचोभिः कमपि नापकुरुते पारुष्यं तस्य वाचि न भवति। तो एवं अस्य मन्त्रस्य जपेन यस्य अन्तःकरणः अर्थात् यस्य अन्तःकरणं शुद्धं जातं स मनसा यं कामं संविभाति तं कामं प्राप्नोति तं लोकं प्राप्नोति ततः आगत्य पुनः जीवन्मुक्तः सन् क्रीडे देववत् मानुषेषु मनुष्येषु स देवता देवसदृशः केवलं तत्र कालक्षेपाय स दिव्यभावम् आसाद्य पुनः भूलोके विहरति। एवं देवं पूजयन् मन्त्रमेतं जप्याद् मन्त्री सर्वलोकप्रियः स्यात्। देवम् एवं सम्पूज्य मन्त्री सर्वेषां प्रियः भवति इष्टान् कामान् प्राप्नोति सम्पन्नवृत्तिः भवति नित्यं शुद्धं तत्परं धाम भूयात्।
तो एवं अस्य कामनया कामान्नाप्नोति तदनन्तरं मोक्षाय तस्य मतिः जायते। अग्रिमे 49तमे पटले मोक्षाय प्रणवस्य उपासना साधना इत्यादीनां विस्तरः भविष्यति। ओंकारः सर्ववेदानां सारतत्त्वं प्रकाशते। तेन चित्तसमाधानं मुमुक्षूणां विधीयते। मुमुक्षूणां ये एकान्ततः ये मुमुक्षवः सन्ति तेषां कृते अन्यत्र एतावता येषां मंत्राणां उल्लेखः जातः तेषु प्रवृत्तिः मापि स्यात्। ते साक्षात् प्रणवम् अवलम्ब्य ते मोक्षाय यतमानाः भवितुम् अर्हन्ति। तो अस्य षोडशीकारणवस्य अवशिष्टः भागः श्वः ध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय